महेश्वरी मोदिनी विमले अरुणे जयिनी सर्वेश्वरी कौलिनी सर्वरोगहर चक्रस्वामिनी रहस्य योगिनी मानिनी चापिनी काशिनी अंकुशिनी महाकामेश्वरी महावज्रेश्वरी महाभवानी सर्वसिद्धिप्रद चक्रस्वामिनी अतिरहस्य योगिनी श्री श्री महाभट्टारिके सर्वानंदमय चक्रस्वामिनी परापर रहस्य योगिनी त्रिपुरे त्रिपुरेशी त्रिपुरसुंदरी त्रिपुरवासिनी त्रिपुराश्री त्रिपुरमालिनी त्रिपुरासिद्धे त्रिपुरांबा महात्रिपुरसुंदरी महामहेश्वरी महामहाराज्ञी महामहाशक्ते महामहागुप्ते महामहाज्ञप्ते महामहानंदे महामहास्कंदे महामहाशये महामहाश्रीचक्रनवरसाम्राज्ञी नमस्ते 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 नमः। एषां विद्यां महासिद्धिदायिनीं स्मृतिमात्रतः अग्निवाता महाक्षोभे राहुरास्य सविन्दरे लण्डरे तस्करे भये संग्रामे सैवत्पदे सर्वत्रयामविक्षोभे भूतप्रेतादिके भये अपस्मारदिव्याधि मृत्युकामादिके भये शाकिनी पूतना रक्षा रक्षा भये मित्रभेदे ग्रहभये।